श्री परमात्मने नमः। ओम श्री ऋषिभ्यो नमः। ओम श्री गुरुभ्यो नमः। ओम श्री भवद्भ्यो नमः। मित्राणि, देववाणी संस्कृतम ई गुरुकुलम यूट्यूब चलदृश्यम प्रति भवतां सर्वेषां हार्दिकं स्वागतम्। अद्य संस्कृत साहित्यस्य कक्षायां वयम् एकां लघु कथां पठिष्यामः। तस्याः कथायाः नाम वर्तते जातिस्वभावः। जातिस्वभावः नाम जातेः स्वभावः, जातेः प्रकृतिः इति उच्यते। अस्तु पठामः। कस्मिंश्चित् वने कश्चन सिंहः पत्न्या सह वसति स्म। कस्मिंश्चित् अरण्ये, जंगले वा एकः सिंहः स्वपत्न्या सह निवासं करोति स्म। कालांतरे तस्य पत्नी पुत्रद्वयं प्रसूतवती। कालांतरे, किंचित् कालानन्तरं, यदा तयोः विवाहः संजातः, पशूनां विवाहः न भवति, परन्तु पुनरपि ते सिंहादयः पशवः केवलं एकया एव सह जीवनं यापयन्ति। यथा महिष्यादयः भवन्ति तथा सिंहादयः न भवन्ति। यथा अस्माकं मनुष्याणाम् एका जीवनसंगिनी भवति, तथैव तेषामपि एका जीवनसंगिनी भवति अथवा जीवनसंगी भवति। अस्तु अग्रे, किञ्चित् कालानन्तरं तस्य पत्नी पुत्रद्वयं प्रसूतवती, जन्म दत्तवती। सिंहः प्रतिदिनं मृगान् मारयित्वा मांसम् आनीय पत्नी पुत्रेभ्यः ददाति स्म। सिंहः आसीत्, तस्य कर्तव्यम् आसीत् गृहस्य व्यवस्थां कर्तुं। तस्मात् सः प्रतिदिनं अरण्यं गत्वा ततः पशून् मारयित्वा तेषां पशूनां मांसं गृहं प्रति आनयति। किमर्थं? तस्य पत्नी भुञ्जीत, तस्य पुत्रौ भुञ्जीयेताम्। अग्रे पश्यतु। एकदा सिंहः मृगान्वेषणार्थं वने अटति स्म। एकदा, एकस्मिन् काले सः सिंहः मृगान्वेषणार्थं, मृगाणाम् अन्वेषणार्थं सः जंगले इतस्ततः भ्रमणं करोति स्म। तत्र सः एकं शृगालशिशुं दृष्टवान्। यदा सः भ्रमन् आसीत् अरण्ये, तदा सः अकस्मात् एकं शृगालस्य शिशुं, बालं दृष्टवान्। करुणया तं शिशुम् आनीय सः पत्न्या हस्ते दत्तवान्। तदा शिशुं दृष्ट्वा तस्य अन्तः करुणा उत्पन्ना। सः मारयितुं न इष्टवान्। तस्य अन्तः तं बालं प्रति करुणा जाता। तस्मात् किम् अभूत्? सः सिंहः तं लघुं शिशुं गृहीत्वा स्वगृहं प्रति आनीतवान्। आनीय च, शिशुम् आनीय किं कृतवान् सः? स्वपत्न्यै प्रदत्तवान्, उक्तवान् भवती अस्यापि पालनं पोषणं च करोतु। सा अपि तं शिशुं मारयितुं न इष्टवती।
यदा सिंहः तस्यै प्रदत्तवान्। यदा सिंही सिंह इत्येतयोः स्वभावः भवति मांसभोजनस्य, परन्तु सा सिंही अपि तं बालं मारयितुं न इच्छां कृतवती। तस्याः अन्तः अपि करुणा संजाता, अतः तं वात्सल्येन स्वपुत्रम् इव पालितवती। किमभूत्? करुणभावनया सा सिंही अपि तं लघुं शृगालबालं स्वपुत्रवत्, यथा स्वपुत्रयोः पालनं पोषणं च कुर्वती आसीत् तथैव सा तस्य अपि पालनं पोषणं च कृतवती। स्वपुत्राभ्यां यथा आहारादिकं ददाति तथा शृगालशिशवे अपि ददाति स्म सा। यथा सा स्वपुत्राभ्यां मांसादिकं भोजनरूपेण ददाति तथैव शृगालबालस्य कृते अपि सा ददाति स्म। अतः ते त्रयः अपि परस्परं भेदं न जानन्ति स्म। समानं तेषां त्रयाणां पालनं पोषणं भासीत्, तस्मात् तेषु परस्परं भेददृष्टिः न संजाता। न कश्चिदपि एवं चिन्तयति एषः शृगालशिशुः वर्तते, अहं सिंहशिशुः अस्मि, एवं न। ते परस्परं यथा भ्रातरः भवन्ति, भ्रातृत्वेन ते परस्परं जीवनं यापयन्तः आसन्, त्रयः, द्वौ सिंही पुत्रौ एकश्च शृगालपुत्रः। एवं ते प्रवृद्धाः, एवं क्रमेण ते इदानीं ज्येष्ठाः सञ्जाताः प्रवृद्धाः। कदाचित् ते त्रयः अपि वने अटन्ति स्म। एकस्मिन् काले ते त्रयः, द्वौ सिंहपुत्रौ अपि च शृगालपुत्रः, ते त्रयः मिलित्वा वने भ्रमणं कुर्वन्तः आसन्। तत्र एकः गजः आगतः। यदा ते भ्रमणं कुर्वन्तः आसन् तस्मिन्नेव काले कुतश्चित् अरण्ये एकः गजः अपि आगतवान्। गजं दृष्ट्वा सिंहपुत्रौ आक्रमणं कर्तुं सिद्धौ। किमभूत्? यथा सिंहपुत्रौ गजं दृष्टवन्तौ, तत्कालमेव तौ गजं मारयितुम् उद्यतौ आस्ताम्। तदा शृगालपुत्रः, भोः एषः गजः अस्माकं कुलस्य शत्रुः। सः शृगालपुत्रः किम् उक्तवान्? तौ, भोः एषः गजः अस्माकं कुलस्य शत्रुः वर्तते, अजातशत्रुः वर्तते, अजातशत्रुः, जन्मजातशत्रुः वर्तते, सः एवं चिन्तयति। अतः तस्य पुरतः न गन्तव्यः इति उक्त्वा ततः गृहं प्रति पलायनं कृतवान्। एवम् उक्त्वा तत्र तदा तस्य पुरतः गजस्य अग्रे न गन्तव्यम् इति उक्त्वा सः पलायनं कृत्वा गृहम् अनुधावितवान्। तं दृष्ट्वा निरुत्साहेन सिंहपुत्रौ अपि गृहम् आगतवन्तौ। शृगालपुत्रः एवम् उक्तवान्, एवं पलायनं कृतवान् च। एतत् सर्वं दृष्ट्वा उभौ सिंहपुत्रौ अपि निराशभावेन, सः उक्तवान् एषः गजः अस्माकं कुलस्य शत्रुः इति, एवं चिन्तयित्वा तौ अपि ततः एव पलायनं कृत्वा गृहं प्रति आगतवन्तौ। अनन्तरं तौ, तदनन्तरं गृहं प्राप्य तौ सिंहपुत्रौ भ्राता गजं दृष्ट्वा भीत्या पलायनं कृतवान् इति पितरम् उक्तवन्तौ। तौ स्वपितरं सिंहम् उक्तवन्तौ,
पिता पिता एषः अस्माकं शृगालपुत्रः भ्राता वर्तते, एषः जात भीत्वा पलायनं कृत्वा गृहं प्रति आगतवान्, अस्मान् अपि उक्तवान्। सिंहः ततः तत् श्रुत्वा कुपितः। एतद् वाक्यं श्रुत्वा सिंहः अकस्मात् क्रुद्धतां प्राप्तवान्, क्रुद्धः जातः। सः भवद्भ्यां सिंहकुलस्य एव अपमानं कृतम् इति पुत्रौ निन्दितवान्। अपि च किं सः सिंहः भवद्भ्यां सिंहकुलस्य एव अपमानं कृतम्। सः स्वपुत्रौ उक्तवान्, भोः त्वन्तौ द्वौ अस्माकं यत् सिंहकुलं वर्तते तस्य अपमानं कृतवन्तौ, पलायनं कृत्वा गृहं प्रति आगतवन्तौ। एवम् उक्त्वा सः निन्दां कृतवान्। सिंही शृगालपुत्रम् एकान्ते उक्तवती, भोः पुत्र। सिंही आसीत् सा शृगालपुत्रं, शृगालपुत्रः आसीत् तम् एकान्ते नीत्वा उक्तवती, भोः पुत्र, हे पुत्र, पुनः कदापि भवान् भवतः भ्रात्रोः उत्साहभङ्गं मा करोतु। शृणोतु, अग्रे कदाचित् अपि भवतः एतौ द्वौ भ्रातरौ तयोः उत्साहभङ्गः कदापि न कर्तव्यः। समीचीनम् इति एवम् उक्तवती। तदा कुपितः शृगालपुत्रः उक्तवान्, एवं श्रुत्वा सः शृगालपुत्रः क्रुद्धः जातः, अम्ब हे मातः, किम् अहं शौर्येण रूपेण वा ताभ्यां हीनः? ते किं मम शौर्यं न्यूनं वर्तते किं ताभ्यां? किमर्थं तौ माम् उपहासौ सर्वदा मम किमर्थम् उपहासं कुर्वन्तौ भवतः? इति एवं शृगालपुत्रः उक्तवान्। सिंही मनसि एव हसित्वा तम् उक्तवती। सिंही मनसि एव हसन्ति तं शृगालपुत्रम् उक्तवती, शूरोऽसि कृतविद्योऽसि दर्शनीयोऽसि पुत्रका, यस्मिन् कुले त्वमुत्पन्नो गजस्तत्र न हन्यते। हे शृगालपुत्र, त्वं शूरोऽसि, जानामि त्वं शूरः, कृतविद्यः अर्थात् विद्वान् अपि अस्ति, दर्शनीयः अस्ति, दर्शनीयोऽपि अस्ति भवान्। यस् परन्तु यस्मिन् कुले त्वम् उत्पन्नः, यस्मिन् कुले तव जन्म जातं, तस्मिन् कुले गजानां हननं न भवति, तत्र कुलस्थाः जनाः गजान् न हन्तुं शक्नुवन्ति। भवान् शूरः अस्ति, भवता विद्याभ्यासः अपि कृतः सामान्यम्, भवान् सुन्दरः अपि अस्ति, तथापि भवान् वस्तुतः शृगालपुत्रः, सर्वं कृतवान् परन्तु शृगालपुत्रः तु इदानीमपि अस्ति खलु। अहं करुणया भवन्तं मम पुत्रम् इव पालितवती, करुणदृष्ट्या अहं तव पालनं पोषणं च स्वपुत्रवत् कृतवती अस्मि, परन्तु भवतः शृगालकुले जाताः गजं मारयितुं शक्ताः न भवन्ति, परन्तु भवतः कुलस्थाः जनाः गजान् हन्तुं न शक्नुवन्ति। भवान् शृगालपुत्रः इति मम पुत्रौ यदि जानीतः तर्हि
भवन्तं मारयिष्यतः एव। शृणोतु इदानीं, यदि मम पुत्रौ एवं जानीयातां यत् त्वं शृगालपुत्रः इति, तदा तौ त्वां मारयिष्यतः, हनिष्यतः। तस्मात् अतः ततः पूर्वमेव भवान् इतः गत्वा स्वजातीयैः शृगालैः सह वासं करोतु इति। अर्थात् तयोः ज्ञानात् पूर्वमेव भवान् इतः शीघ्रं गच्छतु, अपि च स्वशृगालजातीयैः बन्धुभिः सह निवासं करोतु गत्वा इति। तत् श्रुत्वा शृगालपुत्रः लज्जया ततः गतवान्। एवं श्रुत्वा शृगालपुत्रः ततः गतवान् लज्जया। अत्र एका शिक्षा प्रदीयते, जातिस्वभावः कदाचित् अपि न नष्टः भवति। जाति नाम यथा एका मनुष्यजातिः वर्तते, पशुजातिः, पक्षिजातिः, जलचरजातिः, एताः जातयः सन्ति। मनुष्येषु जातयः न सन्ति, मनुष्यः एका जातिः। तत्र ये भेदाः सन्ति ते वर्णभेदाः सन्ति, तेषां स्वभावः तु मनुष्याणां यः स्वभावः अस्ति सः स्वभावः तु कदाचिदपि नाशं गन्तुं न शक्नोति। परन्तु यदा एकः ब्राह्मणवर्गः भवति, क्षत्रियवर्गः भवति, वैश्यवर्गः भवति, अपि च अन्येपि सन्ति, तेषां जातिस्वभावः न भवति। एवं नास्ति खलु, ब्राह्मणः एव विद्याभ्यासः कुर्यात् तस्य स्वभावः अस्ति, नैव। एषः मनुष्यस्य स्वभावः अस्ति, न तु ब्राह्मणस्य स्वभावः अस्ति। विद्या अभ्यासस्य स्वभावः तु मानवमात्रस्य वर्तते, तस्मात् सः मानवमात्रस्य विद्याभ्यासस्वभावः कदाचित् अपि नाशं न गन्तुं शक्नोति। समीचीनम्। तस्मात् एतत् सत्यं वर्तते, जातिस्वभावः कदापि न नष्टः भवति। अस्तु, अत्रैव कथायाः विरामं कुर्मः। अग्रे शीघ्रं नूतनां कथां स्वीकृत्य भवतां पुरतः प्रस्तौमि इति। ॐ शम्।